ईपीजी पाठशालायाम् अत्र भवतां समेषां सुस्वागतं शुभाभिनन्दनं च। मम नाम डॉक्टर विष्णुपद महापात्रो अस्ति। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य न्यायवैशेषिक विभागे सहाचार्यरूपेण कार्यरतो अस्मि। मत्कृते निर्धारित पाठ्यग्रंथ विद्यते। माधवाचार्य प्रणीत सर्वदर्शन संग्रह ग्रंथस्य अख्यपाद दर्शनम। संप्रति तु जगतः निमित्त कारणम जो ही ईश्वर भवति स च ईश्वर अस्ति नास्ति वा इति जिज्ञासा मनसि निधाय अत्र ईश्वर सिद्धौ यः युक्तयः आचार्यैः प्रतिपादिताः उपस्थापिताः तासां युक्तीनाम् अत्र उपस्थापनमपि अस्मिन् पाठ्यक्रमे करिष्यते। एवंच उदयनाचार्याणां यत् वैलक्षण्यं विचक्षणं च चिन्तनं विद्यते ईश्वर सिद्धौ तस्य उपस्थापनम् अत्र करिष्यते। तत्र इदम् आदौ मनसि अवधारणीयं। दार्शनिकानां प्रमुखं लक्ष्यं विद्यते चतुर्विधेषु पुरुषार्थेषु मोक्षस्यैव प्राधान्यं तदेव परमं लक्ष्यं। संसार दुःख भोगात् विमुक्तये संसार दुःख निवृत्तये च शास्त्रकारैः शास्त्रमाध्यमेन बहु प्रयासः कृतः। तेषाम् आचार्याणाम् अयमेव आशयः जनाः कदापि दुःखपङ्कनिमग्नाः न भवन्तु। एतदर्थमेव शास्त्रस्य निर्माणम्। अतः शास्त्राणाम् एकमेव लक्ष्यम् अपवर्गः। स च अपवर्गः कथं भवितुम् अर्हति इति जिज्ञासायां वैदिक दार्शनिकानाम् इदमेव अभिमतं विद्यते। आत्मसाक्षात्कारेणैव मोक्षस्य प्राप्ति भवितुम् अर्हति। स च आत्मसाक्षात्कारः कथं भवितुम् अर्हति इति जिज्ञासायां श्रुतिः प्रमाणं प्रदर्शयति। आत्मावारे द्रष्टव्य श्रोतव्य मंतव्य निदिध्यासितव्यश्च। अर्थात आत्मसाक्षात्कारस्य उपायाः भवन्ति श्रवणं मननं निदिध्यासनं च। अर्थात श्रुतिवाक्येन आत्मविषयकं श्रवणं कर्तव्यम् आदौ। तदनन्तरं तु तस्य मननं पुनः आत्मविषयकं निदिध्यासनं कर्तव्यम्। एतेन उपायेन आत्मसाक्षात्कारः भवितुम् अर्हति। याज्ञवल्क्य ऋषि अपि मैत्रेयीं प्रति निर्दिशति श्रोतव्य श्रुतिवाक्येभ्य मंतव्योश्चपपत्तिभिः मत्वा तु सततं ध्येय एते दर्शन हेतवः। अर्थात आत्मसाक्षात्कारे हेतवः श्रवणं मननं निदिध्यासनं च विद्यन्ते। तत्र न्यायाभिमत षोडश पदार्थेषु अर्थात प्रमाणादि षोडश पदार्थेषु द्वितीय पदार्थ विद्यते प्रमेयम्। तच्च प्रमेयम्
द्वादश प्रकारकं भवति। पूर्वपाठे अस्माभिः पाठितः आत्म शरीरेन्द्रियार्थ बुद्धि मन प्रवृत्ति दोष प्रत्यभाव फल दुःखापवर्गास्तु प्रमेयमिति सूत्रमपि सूत्रकारैः सूत्रितम्। तत्र द्वादशविध प्रमेयेषु प्रथम प्रमेय पदार्थो भवति आत्मा। एवंच वैशेषिक प्रस्थाने द्रव्यादि सप्त पदार्थेषु प्रथमो यो हि पदार्थः द्रव्य पदार्थः स च नवविधो भवति। खित्यप्तेजो मरुद्व्योम काल दिग्देहिनो मन इति, अर्थात पृथ्वी जल तेज वायु आकाश काल दिग आत्मा मनांसि इति नव प्रकारकं द्रव्यम वैशेषिक प्रस्थाने विद्यते। तेषु नवविधेषु द्रव्येषु अष्टमं द्रव्यम भवति आत्मा। सच आत्मा चेतना भवति। तत्रैव आत्मनि ज्ञानं समवाय संबंधेन तिष्ठति। सच आत्मा जीवात्मा परमात्मा भेदेन द्विविधो भवति। जीवात्मा तु प्रति शरीरं भिन्न भवति, परमात्मा तु एक एव। अपि च सच आत्मा विभु व्यापकश्च विद्यते। तत्र आत्मनि समवाय संबंधेन ज्ञानं तिष्ठति। अतः नैयायिकानां मते तु ज्ञानाधिकरणम् आत्मा भवति। ईश्वरस्य परमात्मनः किं स्वरूपम् इति जिज्ञासायामपि इत्थं वक्तुं शक्यते। यद्यपि ज्ञानाधिकरणम् आत्मा भवति, तत्र जीवात्मा परमात्मनोः अयमेव भेदः। नित्यज्ञानवान् ईश्वरो भवति, अनित्यज्ञानवान् जीवात्मा भवति इति। अस्य संसारस्य कार्यरूपत्वात् कोऽपि कर्ता भवेत्, स च कर्ता वयं भवितुं नैव शक्नुमः। कर्ता अस्ति, तत्र कर्तारम् अन्तरा तु कार्यस्य उत्पत्ति भवितुं नार्हति। यत्किमपि कार्यं भवति स तत् कर्तृजन्यं भवति। स च कर्ता एतादृश संसारस्य त्रिभुवनस्य कोऽपि कर्ता भवेत्, स च कर्ता वयं यदि नैव भवामः तर्हि कोऽपि भवेत्, स च ईश्वरेव भवितुम् अर्हति, नान्यथा इति नैयायिकानां सिद्धान्तः विद्यते। परन्तु तत्र केचन अवैदिकाः चार्वाकादयः इत्थं प्रतिपादयन्ति, न्यायशरण्यां प्रमाणचतुष्टयं विद्यते प्रत्यक्षानुमान उपमान शब्दभेदात्। एतेषु चतुर्विधेषु प्रमाणेषु ईश्वरः साधयितुं नैव शक्यते। कुतः इति चेत् प्रत्यक्षं प्रति महत्त्वे सति उद्भूतरूपस्य कारणत्वम् अपेक्षते बाह्यप्रत्यक्षं प्रति। यद्यपि प्रत्यक्षं द्विविधं भवति, बाह्यप्रत्यक्षम् आभ्यन्तरप्रत्यक्षं च, अर्थात् मानसप्रत्यक्षं। तत्र बाह्यप्रत्यक्षं प्रति महत्त्वे सति उद्भूतरूपस्य कारणत्वं कल्प्यते। ईश्वरे रूपाभावात् बाह्यप्रत्यक्षप्रमाणेन ईश्वर साधयितुं नैव शक्यते। परात्मव्यावृत्त विजातीय आत्मनसंयोगस्यैव कारणत्वं मानसप्रत्यक्षे भवति, तच्च ईश्वरे नास्ति इति कृत्वा मानसप्रत्यक्षेनापि ईश्वर वेद्यो न भवति। अतः प्रत्यक्षप्रमाणेन ईश्वर कदापि साधयितुं नैव शक्यते। एवंच अनुमानप्रमाणेन यदि ईश्वर साधयितुं शक्यते, तदपि नैव
युक्तम यतो हि अनुमितौ लिंगज्ञानस्य कारणत्वं स्वीक्रियते। आदौ लिंगदर्शनं, तदनन्तरं व्याप्तिस्मरणं, तदनन्तरं परामर्श, तदनन्तरं च अनुमिति। इयं या प्रक्रिया विद्यते सा प्रक्रिया अत्र न संघटते, यतो हि तत्र लिंगाभावात् व्याप्तिस्मरणस्य अननुभवात् अनुमानेन प्रमाणेन ईश्वरोऽपि साधयितुं नैव शक्यते। उपमान प्रमाणेनापि ईश्वर साधयितुं नैव शक्यते, यतो हि उपमितौ सादृश्य ज्ञानस्य करणत्वम् अतिदेशवाक्यार्थ स्मरणस्य च व्यापारत्वं कल्प्यते। ईश्वरतुल्य वस्तुभावात् तत्र सादृश्य ज्ञानं नैव संभाव्यते। अतः सादृश्य ज्ञानात्मकं यत् उपमानं प्रमाणं तद उपमान प्रमाणेनापि अत्र ईश्वर साधयितुं नैव शक्यते। प्रमेय साधनाय चत्वारि हि प्रमाणानि भवन्ति, प्रत्यक्षमनुमान उपमानं शब्द इति। तत्र प्रत्यक्ष प्रमाणेन ईश्वर सिद्धिः न भवितुम् अर्हति। तथा हि द्रव्यनिष्ठ विषयता संबंधेन प्रत्यक्षं प्रति समवाय संबंधेन रूपं कारणम् इति कार्यकारणभावः। यथा वृक्षपक्षी भवन कलशादिषु द्रव्येषु समवाय संबंधेन रूपं वर्तते, अतस्तत्र विषयता संबंधेन प्रत्यक्षं जायते। ईश्वरस्तावत् आत्मैव, आत्मा च निरूपं द्रव्यं, तथा च ईश्वरे रूपस्य कारणस्य विरहात् तस्य प्रत्यक्षं भवितुं नार्हति। अनुमान प्रमाणेनापि ईश्वर न सिद्ध्यति। ईश्वर साधक लिंगाभावात् येन संबद्धं लिंगम उपलभ्यते तस्य अनुमानेन सिद्धिर्भवति। यथा वह्निना संबद्धो धूमः पर्वते शिखराग्रे यदा दृश्यते तदा तत्र वह्नि अनुमीयते, प्रकृते ईश्वरेण संबद्धं किमपि लिंगम न दृश्यते। वेदेनापि ईश्वरस्य सद्भाव न साधयितुं शक्यः। तथा हि वेदस्तावत् पौर्वापर्य विशेष विशिष्ट नानावर्णात्मकः वर्णास्तु उच्चारितध्वंसितया प्रत्यक्षमेव अनित्या अनुभूयन्ते इति आगमस्य अनित्यत्वं सिद्ध्यति इति नैयायिक सिद्धान्तः। वेदानां च प्रामाण्यम् ईश्वरोच्चरितत्वादेव इत्यपि न्याय सिद्धान्तः। ईश्वरस्य सिद्धि यदि वेदाधीना तदा ईश्वरस्य प्रामाण्यं प्रमाणभूतवेदेन उक्तत्वात् वेदानां प्रामाण्यं प्रमाणभूतेन ईश्वरेण उच्चरितत्वात् इति अन्योन्याश्रय दोष प्रसंगः। वेदानां नित्यत्वं स्वतः एव प्रामाण्यं यदि अभ्युपगम्यते तदा अपसिद्धांत दोषः। वेदानां वर्णसमुदायात्मकानां अनित्यत्वमिति नैयायिक सिद्धान्तेन विरोधात् उपमान प्रमाणेनापि ईश्वर सिद्धि न भवति। यतो हि उपमान प्रमाणं सादृश्य ज्ञानं यथा गोसदृश गवय इति ज्ञानं तच्च संज्ञासंगी संबंध ज्ञानात्मिकाम् उपमितिं जनयति। ईश्वरे तु कस्यचित् सादृश्यं न वर्तते, नापि ईश्वरे सादृश्य दर्शनं संभवति। धर्मिणः ईश्वरस्य प्रत्यक्ष अगोचरत्वात् तथा च प्रत्यक्षानुमानोपमान शब्दः चत्वारि प्रमाणानि इन्यपि ईश्वर न साधयितुं प्रभवन्ति इति चार्वाकादीनां पूर्वपक्षः। तत्र अनुमानेन ईश्वर साधयितुं शक्यते इति अनुमानपक्षः अत्र उपस्थाप्यते। उत्पद्यमानस्य घटस्य कर्ता भवति कुलालः, पटस्य कर्ता भवति कुबिन्दः, एवं उत्पद्यमानानां पर्वतसागरादीनां कश्चित् कर्ता भवेत्, स च कर्ता अस्मदादि अल्पज्ञो जीवः भवितुं न समर्थः। अतः अस्मद्व्यतिरिक्त पर्वतादीनां कर्ता अस्ति इति सिद्ध्यति, स एव ईश्वरः। अनुमान प्रयोगस्तावत् नगसागरादिकं सकर्तृकं कार्यत्वात् कुम्भवत् इति। अत्र नगसागरादिकं पक्षः सकर्तृकत्वं साध्यं कार्यत्वे हेतुः, यत्रत्र कार्यत्वं तत्रत्र सकर्तृकत्वम् इति व्याप्तिः अनुभूयते। परन्तु नगसागरादीनां कार्यत्वं जन्यत्वं न दृश्यते, अतो अनुमानान्तरेण तेषां कार्यत्वं साधनीयम्। तत्र नगसागरादीनां कार्यत्व साधने युक्ति प्रदर्शनम्। अनुमान प्रयोगस्तावत् नगसागरादिकं कार्यं सावयवत्वात् कुम्भवत् इति। कुम्भस्य अवयवा भवन्ति, जायते च कुम्भः, एवं पर्वतादीनाम् अवयवा सन्ति, अतः पर्वतादयो जायन्ते, यत्र सावयवत्वं तत्र कार्यत्वमिति व्याप्तिः। तत्र व्यभिचारस्य आशंका इति पक्षम् आश्रित्य इदमेव वक्तुं शक्यते। नगसागरादिकं कार्यं सावयवत्वात् कुम्भवत् इत्यस्मिन् अनुमाने सावयवत्वं हेतुः तच्च अवयव समवेतत्वम्। आद्ये
अनुमानमेव फलति नगसागरादिकं कार्यम् अवयवसंयोगित्वात् इति। अत्र हेतौ व्यभिचारदोषो भवति। व्यभिचारो नाम साध्याभावद्वृत्तित्वं। प्रकृते साध्यं कार्यत्वं तदभावद् गगनं तत्र वर्तते अवयवसंयोगित्वं। तथा ही घटस्य जे अवयवाः कपालाः तेषां गगनेन साकं संयोग वर्तते। यतो हि गगनं विभु सर्वमूर्तद्रव्य संयोगी कपालश्च मूर्तः। अतः तेषां कपालानां गगनस्य च संयोग भवत्येव। द्वितीय पक्षे अर्थात अवयव समवेतत्व पक्षे अनुमानम एव इत्थं फलति नगसागरादिकं कार्यम् अवयव समवेतत्वादिति। अत्रापि हेतौ व्यभिचारदोष भवति। तथा ही साध्यं कार्यत्वं तदभाववत् तन्तुत्वं। यतो हि तन्तुत्वं जाति अतः नित्यमेव जन्यं न भवति। तन्तुत्वे वर्तते अवयवसमवेतत्वम्। अवयवसमवेतत्वं नाम अवयवनिरूपित समवाय संबंधावच्छिन्नावृत्तित्वम्। अवयवाः तन्तवः तत्र समवायेन वर्तते तन्तुत्वं। याति व्यक्त्यो समवाय संबंधः अतः तन्तूनां तन्तुत्वजातेश्च समवाय संबंधः। इत्थं द्विधापि अनुमानं व्यभिचारदोषग्रस्तम् अतः सव्यभिचारहित्वाभासो भवति इति। तत्र यो हि व्यभिचारदोषः प्रसक्तः तस्य परिहार व्यवस्था इदानीम् उच्यते। सावयवत्वमित्यस्य समवेतद्रव्यत्वमित्यर्थः। एवं सति अनुमान प्रयोग नगसागरादिकं कार्यं समवेतद्रव्यत्वात् घटवदिति। समवेतद्रव्यत्वञ्च समवेतत्वे सति द्रव्यत्वं। तत्र समवेतत्वं नाम समवाय संबंधेन वृत्तित्वं। गगनं निरवयवं द्रव्यं तत्क्वापि समवाय संबंधेन न तिष्ठति। अतः गगने समवेतद्रव्यत्वमिति हेतुः नास्ति। तन्तुत्वं तन्तुषु समवायेन तिष्ठति किन्तु तत् न द्रव्यम् अपितु जातिः। अतः तन्तुत्वेपि समवेतद्रव्यत्वमिति हेतु नास्ति। घटस्तु कपाल समवेतद्रव्यं भवति एवं पटः तन्तुषु समवेतद्रव्यमपि भवति। अतः समवेतद्रव्यत्वं घटपटादिषु भवति तत्रत्र कार्यत्वम् अस्ति इति व्याप्तिः घटते। व्यभिचारदोषः निवार्यते। हेत्वन्तरेणापि कार्यत्वं साधयितुं शक्यते। अनुमानप्रयोगस्तु नगसागरादिकं कार्यम् अवान्तर महत्वाद् घटवत्। महत्वं हि द्विविधम् अपकृष्ट महत्वं परम महत्वं चेति। परम महत्वं तावत् विभुद्रव्येषु आकाशकालदिगात्मसु चतुर्स्येव भवति। अपकृष्ट महत्वं तु त्रेणुकादारभ्य घटादिपर्यन्तेषु जन्यद्रव्येषु भवति। अतः यत्र अपकृष्ट महत्वं तत्र कार्यत्वमिति व्याप्तिः घटते। अपकृष्ट महत्वमेव अवान्तर महत्वमित्यपि विधीयते। नगसागरादीनां सकर्तृकत्व साधन व्यवस्था। एतावता नगसागरादीनां कार्यत्वम् अस्ति इति सिद्धम्। अधुना कार्यत्वेन हेतुना नगसागरादीनां सकर्तृकत्वं साध्यते। नगसागरादिकं सकर्तृकं कार्यत्वात् घटवदिति। अत्र अनुमाने कार्यत्वे हेतुः विरुद्धो न भवति। यतो हि साध्याभावेन व्याप्ते हेतु विरुद्धः। कार्यत्वं हि सकर्तृकत्वाभावेन व्याप्तं न भवति। कार्यत्ववति घटादौ सकर्तृकत्वाभावस्य विरहात्। एवं कार्यत्वरूप हेतु अनेकान्तिको न भवति। यतः साध्याभाववृत्ति हेतु अनेकान्तिकः। कार्यत्वरूप हेतुस्तु सकर्तृकत्वाभाववति परमाणुगगनादौ नैव वर्तते। एवं कार्यत्वरूप हेतु बाधितो न भवति। यस्य साध्याभाव प्रमाणान्तरेण निश्चितः स हेतु बाधितः। कार्यत्वस्य साध्याभाव सकर्तृकत्वाभाव नगसागरादीनाम् अस्ति इति केनापि प्रमाणेन न निश्चितम्। एवं सत्प्रतिपक्षितो हेतु अयं न भवति। यस्य साध्याभाव साधकं हेत्वन्तरं विद्यते स सत्प्रतिपक्षः। कार्यत्वरूप हेतुः साध्याभाव सकर्तृकत्वाभाव तस्य नगसागरादौ अनुमापकं हेत्वन्तरं न हि किंचित् विद्यते। तत्र केचन सत्प्रतिपक्षदोषम् उपस्थापयन्ति। यथा हि शब्दो नित्यश्रावणत्वात् शब्दत्ववादित्यनुमाने शब्दो अनित्यकृतकत्वात् घटवात् इत्येव सत्प्रतिपक्षानुमानं भवति। तथैव नगसागरादिकं सकर्तृकं कार्यत्वात् कुम्भवत् इत्यस्मिन् अनुमाने नगसागरादिकम् अकर्तृकं शरीराजन्यत्वात् गगनवत् इति सत्प्रतिपक्षदोषः भवति। यत्र शरीराजन्यत्वं गगनपरमाण्वादौ तत्र अकर्तृकत्वमिति व्याप्ति वर्तते।
नगादीनां शरीराजन्यत्वमपि वर्तते। घटादीनां निष्पादने कुलालशरीरस्य अपेक्षितत्वेपि नगादीनाम् उत्पत्तौ शरीरापेक्षा न वर्तते। पूर्वं यो हि सत्प्रतिपक्षः उपस्थापितः तस्य निरासः क्रियते। यथा प्रौढस्य सिंहस्य जकश्चित् हरिणशिशु प्रतिभट इति वक्तुम् अशक्यं, तथा अकर्तृकत्व साधकत्वेन उक्त हेतु शरीराजन्यत्वं सकर्तृकत्व साधकस्य कार्यत्वरूप हेतुः प्रतिभटो न भवति दुर्बलत्वेन तुल्यबलत्वाभावात्। तथा हि नगसागरादिकम् अकर्तृकं शरीराजन्यत्वात् इत्यनुमाने शरीराजन्यत्वरूप हेतुः व्यर्थ विशेषण घटितः। यथा पर्वतो वन्यमान् नीलधूमादित्यत्र नीलेति विशेषणस्य न किंचित् प्रयोजनमस्ति, विशेष्यस्य धूमस्यैव अग्निसाधने समर्थत्वात्। तथा प्रकृते शरीरेति विशेषणं निष्प्रयोजनम् अजन्यत्वमात्रस्यैव अकर्तृकत्व साधने समर्थत्वात्। यत्र अजन्यत्वं परमाणुगगनादौ तत्र अकर्तृकत्वस्य सत्त्वेन व्याप्ते सुघटत्वात्। एवञ्च व्यर्थ विशेषणत्व दोष अत्र तिष्ठति। यदि शरीरेति विशेषणं परित्यज्यते तदा नगसागरादिकम् अकर्तृकम् अजन्यत्वात् गगनवद् इत्यनुमानं पर्यवस्यति। अत्र असिद्धिदोष आपतति, यतो हि नगसागरादौ अजन्यत्वं नास्ति। अजन्यत्वं हि उत्पत्तिराहित्यं, नगादीनां तु उत्पत्तिरस्ति। इत्थञ्च नगादिकम् अकर्तृकं शरीराजन्यत्वात् इत्यनुमानस्य व्यर्थविशेषणत्वदोषेण ग्रस्तत्वात् नगादिकम् अकर्तृकम् अजन्यत्वात् इत्यनुमानस्य असिद्धिदोषकबलितत्वात् तद् उभयमपि नगादिकं सकर्तृकं कार्यत्वात् इत्यनुमानस्य तुल्यबलं न भवति, अपितु हीनबलम्। अतो न सत्प्रतिपक्षदोषप्रसङ्गः वर्तते। तत्र केचन उपाधिशङ्काम् उपस्थापयन्ति। तत्र उपाधे किं स्वरूपम् इति जिज्ञासायाम् उच्यते। साध्यव्यापकत्वे सति साधनाव्यापक उपाधीति उच्यते। यथा अयोगलकं धूमवद्वन्ये इत्यत्र आद्रन्दन संयोगः धूमव्यापको भवति, वह्निं प्रति अव्यापकश्च भवति, अतः उपाधीति उच्यते। हेतु सोपाधिकत्वात् दुष्टो भवति। प्रकृते तु नगादिकं सकर्तृकं कार्यत्वादित्यत्र तु उपाधि कश्चिदपि नास्ति। सकर्तृकत्वस्य व्यापकं कार्यत्वस्य अव्यापकं किंचित् वस्तु यदि संभवेत् तर्हि उपाधिशंका। तथा संभवश्च कार्यत्वस्य सकर्तृकत्वं विना क्वचित् दर्शने एव। तच्च व्यभिचारदर्शनम् अनुकूलतर्केण बाध्यते। अनुकूलतर्कश्च यदि अयं नगादि अकर्तृकः स्यात् तदा कार्योऽपि न स्यादिति। यतो हि कर्तृकर्मकरण संप्रदान अधिकरण रूपं कारकचक्रम् अनपेक्ष्य न किंचिदपि कार्यमुत्पत्तुमर्हति। कारकचक्रं च कर्तृधीनम्। कुंभकारो हि मृद्दण्डादीनि स्वेच्छया प्रयोजयति घटमुत्पादयितुं, न तु मृद्दण्डादयः कुंभकारं प्रयोजयन्ति। कर्ता हि कुंभकारादि आदौ मृदादिकं साक्षात्करोति, ततः घटमुत्पादयितुम् इच्छति, ततः प्रयोजते इति प्रसिद्धम्। अतएव कर्तृलक्षणम् इतरकारकप्रयोज्यत्वे सति सकलकारकप्रयोक्तृत्वम् इति ज्ञानचिकीर्षा प्रयत्नाधारत्वम् इति च अभिधीयते। नगसागरादीनाम् अकर्तृकत्वे तावत् कर्तुः प्रधानस्य अभावात् तदधीनं कारकचक्रं न स्यादेव। कारकचक्रस्य कारणसमुदायात्मकस्य विरहे कार्योत्पादसंभवी। एवं सति भवता कारणसमुदायं विना नगसागरादीनाम् उत्पादः स्वीकृत इति महान् प्रमादः स्यात्। इत्थञ्च अनुकूलतर्केण हेतोः साध्यव्याप्यत्वम् अस्ति इति निश्चये जाते उपाधिशंका निवर्तते। तथा हि साध्यव्यापकत्वे सति साधनाव्यापकत्वम् उपाधिलक्षणम्। हेतोः साध्यव्याप्यत्वे निश्चिते सति हेतुं प्रति अव्यापकस्य उपाधित्वेन अभिमतधर्मस्य साध्यव्यापकत्वं भज्यते। यो यद् व्याप्याव्यापकः स तद् अव्यापकः इति नियमात्। एवमेव सकर्तृकत्वव्याप्यस्य कार्यत्वस्य अव्यापकं घटत्वपटत्वादिकं सकर्तृकत्वस्य अव्यापकम् अतो नोपाधि कश्चिदत्र संभवति। अयमेव अर्थः अत्र श्लोके संग्रहीतः। अनुकूलेन तर्केण सनाथे सति साधने साध्यव्यापकताभंगात् पक्षे नोपाधि संभवः। तत्र ईश्वरस्य शरीरमस्ति न वा इति जिज्ञासायाम् आदौ ईश्वरस्य अशरीरित्व व्यवस्थापना क्रियते। ईश्वर
नगसागरादीनां कर्ता इति अंगीकारे ईश्वरः शरीरीति स्वीकार अपरिहार्यो भवेत्। तथा च अनुमानम् ईश्वरः शरीरी कर्तृत्वात् कुलालवत् इति। यत्रत्र कर्तृत्वं तत्रत्र शरीरत्वम् इति व्याप्ति भवति। कुलाल कुविन्दादीनां घटपटादि कर्तॄणां शरीरित्वात् तथा च ईश्वरस्यापि नगसागरादि कर्तृत्वात् शरीरित्वं स्यात्। इत्थं च नगसागरादि कर्तृत्वेन ईश्वरस्य साधने शरीरित्वं स्यादिति प्रतिकूलतर्कः जागर्ति। अतः ईश्वरस्य कर्तृत्वं न साधयितुं शक्यते इति। अत्र प्रतिकूलतर्कस्य निराकरणम् इत्थं करिष्यते। तथा हि ईश्वरः शरीरी कर्तृत्वात् कुलालवत् इत्यस्मिन् अनुमाने पक्षस्य ईश्वरस्य प्रसिद्धि अस्ति उत न। आद्ये ईश्वरस्य प्रसिद्धि वेद प्रमाणेनैव इत्यङ्गीकर्तव्यम्। प्रमाणान्तरस्य ईश्वरस्य साधकस्य इदानीम् अभावात् तथा च वेदेनैव ईश्वरस्य अशरीरत्वम् अपि उक्तम्। अतः वेदेन अनुमानम् इदं बाधितं भवति। शरीरित्व साधकं न भवति। वेदवाक्यं तावत् अशरीरं भावसन्तं प्रियाप्रियेण स्पृशतः अपाणिपादो जवनो गृहीता पश्यत्य चक्षु स शृणोत्यकरणः सवेत्ति वेद्यं न च तस्यास्ति वेत्ता तमाहरग्र्यं पुरुषं महान्तम् इति। द्वितीये पक्षस्य ईश्वरस्य अप्रसिद्धत्वात् आश्रयासिद्धिदोषेण कबलितम् इदम् अनुमानं हेत्वाभासो भवति। यथा गगनारविन्दं सुरभि अरविन्दत्वादित्याश्रयासिद्धम् अनुमानं न साध्यसाधकं भवति। अयम् अर्थः श्लोकेन अनेन संग्रहीतः। आगमादे प्रमाणत्वे बाधनात् अनिषेधनम् आभासत्वे तु सैव स्यात् आश्रयासिद्धिरुद्धता। ईश्वर सिद्धौ विशेषमादाय आक्षेपः उपस्थाप्यते। ईश्वर ही नित्यद्रव्यम्। नित्यद्रव्येषु सर्वत्र चतुर्विध परमाणुषु आकाशकाल दिगात्मसु च विशेषाख्य पदार्थ नैयायिकैः अंगीक्रियते। विशेषश्च स्वभावत एव इतर विलक्षणः। तेन कारणेन तदाश्रयीभूत द्रव्याणाम् इतर भेदः सिद्ध्यति। तथा च जगति जीवानां कुलाल कुविन्दादीनां कर्तृत्वं दृष्ट्वा तत्सालक्षण्येन ईश्वर सर्वतो विलक्षण विशेषवान् कथं साधयितुं शक्यते। ईश्वरस्य इतर सालक्षण्ये विलक्षण विशेषवत्वं न स्यात्। विलक्षण विशेषवत्वोपगमे इतर सालक्षण्यं न स्यात् इति आशंका। अत्र अयमेव परिहारः। ईश्वरे इतर विलक्षणो विशेषो ज्ञातो यदि तदा जीवेषु क्वापि अविद्यमानस्य जगत्कर्तृत्वस्य ईश्वरे सत्वात् तत्र सर्वतो विलक्षण विशेषस्य सत्वं न विरुध्यते। यदि ईश्वरे विशेषस्य सत्वं न ज्ञातं तदा विरोधस्य उद्भावनं नैव संभवति इति। तत्र ईश्वर सिद्धौ जुक्त्यन्तराणि प्रदर्शयन्ति आचार्या। कार्यत्वमिव अन्यानि बहुनि लिंगानि ईश्वर साधन समर्थानि उपलभ्यन्ते। तानि लिंगानि श्रीमद् उदयनाचार्येण न्याय कुसुमांजलि ग्रंथे संगृहीतानि। कार्यायोजन धृत्यादेः पदार्थ प्रत्ययतः श्रुतेः वाक्यात् संख्या विशेषाच्च साध्यो विश्वविदव्ययः। अत्र भाव प्रधान निर्देशात् कार्यत्वं कर्मत्वं धृतित्वं नाशत्वं व्यवहारत्वं प्रमात्वं वेदत्वं वाक्यत्वं संख्या विशेषत्वम् इति नवलिंगानि लभ्यन्ते। श्लोके आयोजनं कर्म आदिपदं नाशपरं पदं पद्यते अनेनेति व्युत्पत्त्या व्यवहार आद्यम अनुमानं तावत् निरूपितम् एव। द्वितीयम् अनुमानम् इदानीं प्रदर्श्यते। स्वर्गाद्यकालीन द्यणुक प्रयोजकं कर्म प्रयत्नजन्यं कर्मत्वात् गवानेनादि कर्मवत् इति जानाति इच्छति यतते इति क्रमेण ज्ञानेच्छा प्रयत्नानाम् अस्मदात्मनि उत्पादे सति ततः क्रिया जायते। तत्र ज्ञानम् इच्छां प्रति कारणम् इच्छां प्रयत्नं प्रति कारणं प्रयत्नश्च क्रियां प्रति कारणम्। अस्मदात्मनः प्रयत्नवशात् अस्मदीय शरीरे चलनं जायते। गवानेन घटानेनादि क्रिया जायन्ते। शरीरगत क्रिया चेष्टा इति उच्यते। यथा चेष्टात्मक क्रियां प्रति प्रयत्नः कारणं तथा चेष्टानामात्मिकां घटादिगत क्रियां प्रत्यपि प्रयत्नः कारणं भवेत्। जगतो अस्य सृष्टिकाले परमाणुद्वय संयोगेन द्यणुकं द्यणुकत्रय संयोगेन त्र्यणुकम् इत्येवं क्रमेण स्थूलं जगत् उद्भूता।
संयोगम प्रति क्रिया कारणम तथा च सृष्टि काले अस्मदादीनां जीवानां अभावेपि परमाणु क्रिया उत्पन्नेति सिद्धम। क्रियायाश्च प्रयत्न सापेक्षत्वात् सृष्टि काले च जीवानां विरहात् अस्मदादि जीव व्यतिरिक्त चेतना तदा आसीत्। जदीय प्रयत्नवशात् एव परमाणुषु क्रिया उत्पन्नेति अनुमीयते। इत्थं च यत्र क्रियात्वं तत्र प्रयत्नजन्यत्वम् इति प्रकृत हेतु साध्ययो व्याप्तिः गवानेनादो हेतु साध्ययो साहचर्य दर्शनेन व्याप्तिरेषा निश्चीयते। क्रियां प्रति प्रयत्नः कारणम् इति कार्यकारण भाव अस्मिन् अनुमाने अनुकूलतर्को भवति। तृतीयम् अनुमानं यथा गुरुत्ववतां धृतिः पतन प्रतिबंधक प्रयत्न प्रयुक्तः धृतित्वापाख्यी धृतिवत्। पतन क्रियां प्रति गुरुत्वं कारणम् अतएव गुरुत्ववन्ति वस्तूनि फलपाषाणादीनि पतन्ति पक्षिणस्तु न पतन्ति यतो हि तत्र पतन कारणस्य गुरुत्वस्य सत्त्वेपि पतन प्रतिबंधकः धारणानुकूलः प्रयत्नो वर्तते। एवमेव गुरुत्ववतां ब्रह्माण्डादीनां पतनं न भवति। अतः पतन प्रतिबंधकः कश्चन प्रयत्न विशेषो वर्तते इति अनुमीयते। तद्वानेव ईश्वरः यत्र धृतित्वं तत्र पतन प्रतिबंधक प्रयत्न प्रयुक्तत्वम् इति व्याप्तिरपि विद्यते। आकाशे उड्डयतां पक्षिणां पतनाभावेन धृतिः सिद्ध्यति। तत्र हेतुसाध्ययो साहचर्यस्य उपलभ्यमानत्वात् व्याप्तिः निश्चीयते। धृतिश्च पतनानुत्पाद प्रयोजक व्यापारः। चतुर्थम अनुमानं यथा ब्रह्माण्डनाशः प्रयत्नजन्य नाशत्वात् घटनाशवत् इति। चैत्रादीनामपि प्रयत्न मुद्गर प्रहारादि द्वारा घटं नाशयति। अतः नाशं प्रति प्रयत्न कारणमिति कार्यकारणभाव सिद्धः। प्रलय काले यः ब्रह्माण्डनाशो भवति केनचित् प्रयत्न विशेषेण जन्यते स च प्रयत्न विशेष अल्पज्ञानां जीवानाम् अस्माकं भवितुं नार्हति इत्यतः अस्मद्व्यतिरिक्त प्रयत्न विशेषवान् आत्मा सिद्ध्यति स एव ईश्वरः। पंचमानुमानं यथा घटादि व्यवहार स्वतंत्र पुरुष प्रयोज्य व्यवहारत्वात् आधुनिक कल्पित लिप्यादि व्यवहारवत् लोके अकारैकारादीनां तत्तद्वर्णानां बोधनाय तत्तत्प्रदेशेषु अनेके लिपिविशेषाः प्रयुज्यन्ते। ते च लिपिविशेषाः आधुनिकैः तत्तत्पुरुषैः कल्पिता वर्तन्ते। एवमेव लोके शासनादिमद्व्यक्तिबोधनाय गोशब्द प्रयोगः कंबग्रीवादिमद्व्यक्तिबोधनाय घटशब्द प्रयोग वर्तते। स च स्वतंत्रेण केनचित् पुरुषविशेषेण प्रयुक्त वर्तते। स च पुरुष अस्मदादि भवितुं नार्हति यतः व्यवहारोऽयम् अनादि दृश्यते। अतः अस्मद्व्यतिरिक्त चेतन सिद्ध्यति स एव ईश्वर इति। षष्ठानुमानं यथा वेदजन्य प्रमा वक्तृ यथार्थ वाक्यार्थ ज्ञानजन्या शब्द प्रमात्वात् चैत्रीय वाक्यजन्य प्रमावदिति। शत्रूणां प्रमात्मक शाब्दबोध जायमान वक्तु पुरुषस्य प्रमात्मक वाक्यार्थ ज्ञानम अपेक्षते। जाथार्थेन वाक्यार्थं ज्ञात्वा वक्त्रा उच्चरितात् वाक्यात् श्रोतुः पुरुषस्य यथार्थ शाब्दबोध उदेति। यथा पित्रादिभिः आप्ते उच्चरितात् वाक्यात् प्रमात्मक शाब्दबोध जायते तत्र वक्तुः पित्रादे यथार्थं वाक्यार्थ ज्ञानम हेतुर्भवति। यथा वेदवाक्येभ्यो जायमान शाब्दबोध प्रमात्मको वर्तते। अतः वेदानां वक्तुः यथार्थ वाक्यार्थ ज्ञानम तत्र हेतु इति सिद्ध्यति। तच्च ज्ञानम अस्मदादीनां अल्पज्ञानं भवितुं नार्हति। अतः अतिरिक्त चेतनः सिद्ध्यति स एव ईश्वरः। सप्तमानुमानं यथा वेदः असंसारी पुरुष प्रणीतः वेदत्वात् जन्नैवं तन्नैवं यथा काव्यमिति। काव्येषु रघुवंशादिषु पुरुष प्रणीतेषु असंसारी पुरुष प्रणीतत्वं नास्ति वेदत्वमपि नास्ति। अतः अत्र हेतु साध्ययो व्यतिरेक व्याप्ति भवति। यत्र असंसारी पुरुष प्रणीतत्वाभाव तत्र वेदत्वाभाव इति। इत्थं वेदत्वस्य असंसारी पुरुष प्रणीतत्व व्याप्तत्वात् वेदत्व रूप हेतुमति पक्षे वेदे असंसारी पुरुष प्रणीतत्वं सिद्ध्यति। अष्टमानुमानं यथा वेदः पौरुषेयः वाक्यत्वात् भारतादिवत् महाभारतादि वाक्यानि व्यासादिभिः पुरुषैः प्रणीतानि एवं वेदवाक्यानि केनचित् पुरुषविशेषेण प्रणीतानि भवेयुः स एव च पुरुषविशेषः अस्मद्व्यतिरिक्त ईश्वर इत्युच्यते। नवमानुमानं यथा द्व्यणुकपरिमाणजनिका संख्या अपेक्षा बुद्धिजन्या एकत्वान्य संख्यात्वात् पूर्ववर्ती घटद्वैगत द्वित्व संख्यावत् इति।
पूर्ववर्ती घटयो अयमेक इत्याकारिका अपेक्षा बुद्धि अस्माकं जायते, ततः परम तयो घटयो द्वित्व संख्या उत्पद्यते एवं त्रित्वादि संख्या भी अपेक्षा बुद्धुत्पादात् पश्चात् जायन्ते। द्यणुकगतम अणुपरिमाणं प्रति परमाणुद्वयगत द्वित्व संख्या असमवायी कारणं भवति, तस्या द्वित्व संख्याया कारणम् अपेक्षा बुद्धि, सा च अपेक्षा बुद्धि अस्मदादीनां जीवानां भवितुं नारति, यतो हि अयमेक इत्याकारिका अपेक्षा बुद्धि प्रत्यक्षयोग्ये विषये एव भवति, न प्रत्यक्षायोग्ये परमाणवस्तावत् अस्माकं प्रत्यक्षागोचरः। अतः अस्मद्व्यतिरिक्तस्यैव कस्यचन पुरुषविशेषस्य सा अपेक्षा बुद्धि भवेत्, स एव पुरुषविशेष ईश्वरः। तत्र ईश्वरस्य जगन्नियामकत्वं नैयायिकैः स्वीक्रियते, अतः ईश्वरस्य जगत्सृष्टित्व विषये किञ्चित् उपस्थाप्यते। ईश्वरः सर्वज्ञ सर्वशक्तश्च, स च स्वेच्छया जगत् सृजति पालयति नाशयति इति नैयायिकानां सिद्धान्तः। विमृश्यते चेत् प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते इति न्यायः। तथा च सर्वज्ञ ईश्वर जगन्निर्माण कर्मणि किमर्थं प्रवर्तते, स्वार्थमुद्दिश्य प्रवर्तते उत परार्थमुद्दिश्य, तत्र न आद्यपक्ष संभवति, यतो हि ईश्वर अवाप्त सकल कामः न तेन किंचित् प्राप्तव्यं प्रयोजनमस्ति, तदुक्तं नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि इति भगवद्गीतायां तत्र व्यासाचार्येण उक्तं। तथा च प्राप्तव्यम् इष्टं निवर्तनीयम् अनिष्टं वा तस्य नास्ति, अतः इष्टप्राप्ति रूपम अनिष्ट निवृत्ति रूपम वा प्रयोजनम ईश्वरस्य नैव भवितुमर्हति, नापि द्वितीय पक्ष घटते, यतो हि अन्यस्य प्रयोजनाय प्रवर्तमानं पुरुषं प्रेक्ष्यावन्तं न मन्यते लोकः, ईश्वरस्तु प्रेक्ष्यवान् यदि अन्येषां दुःख परिहाराय करुणया प्रवृत्ति प्रेक्ष्यावतां भवति इति उच्यते, तदा ईश्वर करुणया जगत् सृजन् सर्वानपि प्राणिनः सुखिन एव सृजेत्, न तु दुःखदीनान्। स्वार्थमनपेक्ष्य परदुःख प्रहाणेच्छा ही कारुण्यम, तस्माद् ईश्वरस्य जगत् सृष्टि नैव संघटते इति एष अर्थः संगृहीतः अत्र श्लोके। प्रयोजनमुद्दिश्य न मन्दोऽपि प्रवर्तते, जगच्च सृजतस्तस्य किं नाम न कृतं भवेत्। अत्रायं परिहारः ईश्वर करुणैव जगन्निर्माणे प्रवर्तते, न तु स्वार्थमुद्दिश्य। सृज्यमान प्राणिभिः पूर्वजन्मसु कृत सुकृत दुष्कृत परिपाकम अनुसृत्य कांश्चन प्राणिनः सुखिनः करोति, कांश्चन प्राणिनः दुःखिनः करोति, अतो न ईश्वरस्य करुणाभंग नापि विषमदृष्टिः। यदि ईश्वर प्राणिकृत कर्मानुसारमेव सृजति, तदा ईश्वरस्य जगन्निर्माणे कर्माधीनत्वात् स्वातन्त्र्यं न स्यात् इत्येषा शंका अत्र अवतरति। तत्रेदं समाधानं, यदि लोकः क्वचित् अन्वारंभन प्रसंगे स्वहस्तपादादीना अवयवेन व्यवधानं न मन्यते, तथात्र प्राणिकृत कर्मापि जगदंतर्गतम ईश्वर कारितमिति ईश्वरस्य कर्मापेक्षयामपि न परावलंबितत्वम्। प्रत्युत स्वारब्ध कार्यस्य साधनमपि स्वाधीनमेवेति ईश्वरस्य स्वातंत्र उत्कर्ष एव तदुक्तं स्वांगम स्वव्यवधायकं न भवति इति। एतेन अस्माभिः ज्ञातम् अस्य संसारस्य कोऽपि कर्ता अस्ति। न्यायाभिमतेषु कारणत्रयेषु समवाय कारण असमवाय कारण निमित्त कारणत्रयेषु तत्र ईश्वर एव जगतः निमित्त कारणं भवति। तद्यथा अनुमानेन सिद्ध्यति, तथा च उक्तम् उदयनाचार्यै कार्यायोजनधृत्यादे पदार्थ प्रत्ययतः श्रुते वाक्यात् संख्या विशेषाच्च साध्यो विश्वविदव्ययः इत्यत्र नवविध हेतुवाक्येन आचार्यैः उदयनाचार्यैः ईश्वरः साधितः। एतेन अस्माभिः ज्ञातं यः खलु संसारे कोऽपि ईश्वरः अस्ति, स च अनुमानवेद्यः। घटपटादि कार्यं प्रति यद्यपि कुलालस्य तन्तुवायस्य च निमित्त कारणत्वं स्वीक्रियते, तथैव नगपृथिव्यादीनामपि कश्चित् कर्ता भवेत्, स च कर्ता अस्मदादीनां न संभवति इति तत्कर्तृत्वेन ईश्वरकर्तृत्वेन ईश्वर सिद्धि भवति। इदमपि परिशेषानुमानेन ईश्वरस्य जगत्कर्तृत्वं सिद्ध्यति। स च ईश्वर जगत्कर्ता भवति, सर्वज्ञो भवति, शरीररहितोऽपि भवति। एवञ्च ईश्वर सिद्धौ आगम प्रमाणमपि तत्र आचार्यैः प्रदर्श्यते। द्वावा भूमि
जनयन् देव एक विश्वस्य कर्ता स्वर्गलोकस्य मर्त्यलोकस्य च एक एव कर्ता भवति स एव कर्ता भुवनस्य रक्षकोऽपि भवति। अतः ईश्वर अस्ति स च ईश्वर अनुमानवेद्यो भवति शब्द प्रमाणवेद्योऽपि भवति इति नैयायिकानां सिद्धांत विद्यते। तादृशं सिद्धांतम् अत्र उपस्थाप्य अत्रैव विरम्यते। धन्यवादः। नमो नमः।